समेतस्य पुत्रस्य सपुत्रकस्य क्षेम स्थैर्य धैर्य वीर्य विजय हभय आयुः आरोग्य ऐश्वर्य अभिवर्धर्थं सकलकार्य अनुकूल सिद्ध्यर्थं श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्यमुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद। प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यर्चतार्कसदृशीं परमाङ्कसंस्थां ಧ್ಯಾಯೇದ್ವಿಧೀಶನುತಪಾದಯುಗಾಂ ಜನಿತ್ರೀಂ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಅರ್ಚಕ ವರೇಣ್ಯರು ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಕೂಡ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅತ್ಯಂತ ವಿಶೇಷವಾಗಿ ನೆರವೇರಿಸಿಕೊಡುತ್ತಿದ್ದಾರೆ. ಕ್ಷೇತ್ರ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರ, ಆ ಕ್ಷೇತ್ರದಲ್ಲಿ ನಡೀತಾ ಇರತಕ್ಕಂತಹ ಪದ್ಮ ಸರೋವರದ ತೀರದಲ್ಲಿ ನಡೀತಾ ಇರತಕ್ಕಂತಹ ಈ ಉತ್ಸವದಲ್ಲಿ ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದ ಭಕ್ತರು ಪ್ರತ್ಯಕ್ಷವಾಗಿ ಮತ್ತು ಅನೇಕರು ಅವರವರ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡು ಪರೋಕ್ಷವಾಗಿ ಪಾಲ್ಗೊಳ್ಳುತ್ತಾ ಇದ್ದಾರೆ. ಅವರೆಲ್ಲರಿಂದಲೂ ಕೂಡ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದೊಂದಿಗೆ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿ, ಮನಃಶುದ್ಧಿಯನ್ನು ಸಂಪಾದಿಸಿಕೊಡ್ತಕ್ಕಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅಥವಾ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಆರಂಭಿಸಿದ್ದಾರೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದ ನಂತರದಲ್ಲಿ ರಕ್ಷಾಬಂಧನ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಯ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುವಂತಹದ್ದು, ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡ್ತಾರೆ. ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ರಕ್ಷಾಬಂಧನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟ ನಂತರದಲ್ಲಿ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆ ಕಾರ್ಯಕ್ರಮ ಇರುತ್ತದೆ. 33 ಕೋಟಿ ದೇವತೆಗಳ ಪ್ರತಿನಿಧಿಯಾಗಿ ಅಗ್ನಿಕುಂಡದಲ್ಲಿ ಅಗ್ನಿದೇವರ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡ್ತಾರೆ. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರದಲ್ಲಿ ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಇರುತ್ತದೆ. ಪೂರ್ವದಲ್ಲಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ವಿಶೇಷವಾಗಿ ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು, ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಪುಷ್ಪಮಾಲೆ ಅದರ ಮೇಲೆ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಕೂಡ ಅರ್ಪಿಸುವಂತಹದ್ದು. ಹೀಗೆ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಕೂಡ ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ಮಂಗಳಕರವಾದಂತಹ ತಾಯಿಯ ಈ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ನಡೀತಿದೆ. ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡ್ತಾರೆ. ಮಾಲಾ ಪರಿವರ್ತನೆಯ ಅಕ್ಷತಾರೋಪಣೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಮಾಡುತ್ತಾ ವೇದವೇದ್ಯನಾದ ಶ್ರೀ ಶ್ರೀನಿವಾಸನನ್ನು ಸ್ತುತಿಸುತ್ತಿದ್ದರೆ ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ತಮ್ಮ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಂಡ ಭಕ್ತರಿಗೆಲ್ಲರಿಗೂ ಕೂಡ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುವ ಭಾಗ್ಯವನ್ನು, ಶ್ರವಣರೂಪವಾದ ಭಕ್ತಿಯನ್ನು ಮಾಡುವ ಸೌಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಡ್ತಾ ಇರತಕ್ಕಂಥದ್ದು. ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಶ್ರೀನಿವಾಸದೇವರ ಪದ್ಮಾವತಿಯಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ವೈಭವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಾವು ಮಾತ್ರ ಅಲ್ಲ, ನಮ್ಮ ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನೆಲ್ಲರನ್ನು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳನ್ನಾಗಿ ಮಾಡುತ್ತಾ ಜಗದೊಡೆಯನ ಪರಮಾನುಗ್ರಹವನ್ನು ಪಡೆದುಕೊಳ್ಳೋಣ. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. ಸರಸಿಜ ನಿಲಯೇ ಸರೋಜಹಸ್ತೆ ಧವಲತರಾಂಶುಕಗಂಧಮಾಲ್ಯಶೋಭೆ ಭಗವತಿ ಹರಿವಲ್ಲಭೆ ಮನೋಜ್ಞೆ ತ್ರಿಭುವನಭೂತಿಕರಿ ಪ್ರಸೀದ ಮಹ್ಯಂ. ಮೂರು ಲೋಕಕ್ಕೂ ಕೂಡ ವಿಶೇಷವಾದ ಸಿದ್ಧಿಯನ್ನು ಉಂಟು ಮಾಡಿಕೊಡತಕ್ಕಂತಹ ಹೇ ತಾಯಿ, ನನ್ನಲ್ಲಿ ಪ್ರಸನ್ನಳಾಗು. ಭಗವಂತನ ತತ್ವಜ್ಞಾನವನ್ನು ನೀಡು. ಹೊಸ ಕಣ್ಣು ಎನಗೆ ಹಚ್ಚಲಿ ಬೇಕು ಜಗದಂಬ ವಸುದೇವ ಸುತನ ಕಾಂಬುದಕ್ಕೆ. ಆ ಭಗವಂತನನ್ನು ತಿಳಿದುಕೊಳ್ಳಲಿಕ್ಕೆ ಜ್ಞಾನ ಚಕ್ಷುಷನ್ನು ನೀಡಿ ನಮ್ಮನ್ನು ಉದ್ಧರಿಸು, ಜ್ಞಾನ ಭಕ್ತಿ ವೈರಾಗ್ಯವನ್ನು ಕೊಡು ಎಂಬುದಾಗಿ ಆ ತಾಯಿಯ ಪಾದಪದ್ಮಗಳಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸೋಣ. ಅದ್ಭುತವಾದಂತಹ ಅವಕಾಶವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ವಿಶಿಷ್ಟವಾದ ಪುಣ್ಯಪ್ರದವಾದಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ತಾಯಿಯ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗೋಣ, ಭಗವಂತನ ವಿಶೇಷವಾದಂತಹ ಕರುಣೆಗೆ ಪಾತ್ರರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. येन देवा अपुनत येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानीरध्येति ऋषिभिः संभर्तगं रसं सर्वगं सपूतमश्नाति सुदितं मातरिश्वना। पावमानीर्य अध्येति ऋषिभिः संभर्तगं रसं तस्मै सरस्वती दुहे। क्षीरगं सर्पिर्मधोदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः। ऋषिभिः संभर्तो रसः ब्राह्मणे सुमृदगं हितं पावमा समर्थयाः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः। ऋषिभिः संभर्तो रसः ब्राह्मणे सुमृदगं हितं तेन देवाः पवित्रेण आत्मानं पुनते सदा। तेन सहस्रधारेण पावमान्यः पुनन्तु मां। राजापत्यं पवित्रं सदोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं ओतं ब्रह्म पुनीमहे। इन्द्रस्सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा। जातवेदामोर्जयन्त्या पुनातु भोर्भुवः सुवः तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। प्राचीनमगं समिति प्राचीनमगं संकरोति देवमनुष्या इति देवमनुष्याः। दिशः वीति अभजन्त प्राचीं देवाः दक्षिणा पितरः प्रतीचीं मनुष्याः उदीचीं रुद्राः। यत् प्राचीनमगं समिति प्राचीनमगं संकरोति देवलोकमिति देवलोकम् एव तद् यजमानः उपावर्तत इत्युपा आवर्तते परिति श्रयति अन्तर्हित इत्यन्तः हितः हि देवलोक इति देवलोकः। मनुष्यलोकादिति मनुष्यलोकात्। न अस्माद् लोकाद् स्वेतव्यमिति सूयेतव्यम् इव इति आहुः। कः हि तद् वेद? यदि अमुष्मिन् लोके अस्ति वा न वा इति दिक्षु अतिकाशान् करोति उभयोः लोकयोः अभिजित्या इत्यभिजित्यै। केशस्मश्रुति केशस्मश्रु वपते नखानि नीति कृन्दते मृता वै एषा त्वग् अमेध्या। यद् केशस्मश्रुति केशस्मश्रु मृताम् एव त्वचम् अमेध्या। अपहत्येत्यपहत्या यज्ञियः भूत्वा मेधम् उपेति येति। गिरसः स्वर्गमिति सुवहागं लोकं यन्तः अप्सित्यपसु दीक्षा तपसि इति दीक्षा तपसि प्रेति अवेशयन् अप्सित्यपसु स्नाति साक्षादिति साक्षात् एव दीक्षा तपसि इति दीक्षा तपसि अवेति रुन्धे। तीर्थे स्नाति तीर्थे हि ते तां प्रेति अवेशयन् तीर्थे स्नाति तीर्थम् एव समानानां भवति। अपः अस्नाति अन्तर्तः एव मेध्यः भवति वाससा। दीक्षयति सौम्यं वै क्षौमं देवतया सोमं एषः देवताम् उपेति येति यः दीक्षते। सोमस्य तनूः असि तनुवं मे पाहि इति आह। स्वाम् एव देवताम् उपेति येति अथो इति आशिषमित्याशिषम् एव एताम् येति शास्ते अग्नेः तोषाधानमिति तोष आधानं वायोः वातपानमिति वातपानं पितॄणां निमिः ओषधीनां प्रघात इति प्रघातः। आदित्यानां प्राचीनदान इति प्राचीनदानः। विश्वेषां देवानां ओतुः नक्षत्राणाम् अतिकाशाः तत् वै एतत् सर्वदेवत्यमिति सर्वदेवत्यं यत् वासः यत् वाससा दीक्षयति। सर्वाभिः एव एनं देवताभिः दीक्षयति। बहिः प्राण इति बहिः प्राणः वै मनुष्यः तस्य असनं प्राण इति प्राणः अस्नाति स प्राण इति स प्राणः एव दीक्षते। आसितः भवति यावान् एव अस्य प्राण इति प्राणः तेन सह मेधम् उपेति येति। हृतं देवानां मस्तु पितॄणां निष्पक्वमिति निःपक्वं मनुष्याणां तत् वै एतत् सर्वदेवत्यमिति सर्वदेवत्यं यत् नवनीतमिति नवनीतं यत् नवनीतेनेति नवनीतेन अभ्यङ्क्त इत्यभिअङ्क्ते। सर्वाः एव देवताः प्रीणाति प्रच्युत इति प्रच्युतः वै एषः अस्माद् अगतः देवलोकमिति देवलोकं यः दीक्षितः। अन्तरा इव नवनीतमिति नवनीतं तस्मात् नवनीतेनेति नवनीतेन अभीति अङ्क्ते। अनुलोममित्यनुलोमं यजुषा व्यावृत्या इति वि आवृत्यै। इन्द्रः वृत्रम् अहन् तस्य कनीनिका परेति अपतत् तत् आञ्जनमित्या अञ्जनम् अभवत् यद् आङ्क्त इत्या अङ्क्ते चक्षुः एव भ्रातृव्यस्य वृङ्क्ते दक्षिणं पूर्वं येति अङ्क्ते सव्यं हि पूर्वं मनुष्याः। आञ्जत इत्या अञ्जते नानीति धावते नीति इव हि मनुष्याः धावन्ते पञ्च कृत्वा येति अङ्क्ते। पञ्च अक्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्क्तः यज्ञः यज्ञम् एव अवेति रुन्धे परिमितमिति परिमितं येति अङ्क्ते अपरिमितमित्यपरिमितं हि मनुष्याः। आञ्जत इत्या अञ्जते सतूलयेति सा तूलया येति अङ्क्ते अपतूलयेत्यपतूलया हि मनुष्याः। आञ्जत इत्या अञ्जते व्यावृत्या इति वि आवृत्यै यद् अपतूलयेत्यपतूलया। आञ्जितेत्या अञ्जिता वज्रः इव स्यात् सतूलयेति सा तूलया। येति अङ्क्ते मित्रत्वायेति मित्रत्वाय इन्द्रः वृत्रम् अहन्ने सः अपः अभीति अम्रियतातासां यत् मेध्यं यज्ञियं सदेवमिति स देवम् आसीत् तत् अपावदिति अक्रामत् ते दर्भाः अभवन् यत् दर्भपुञ्जीलैरिति दर्भः पुञ्जीलैः पवयति याः एव मेध्याः यज्ञियाः सदेवा इति सा देवाः अपः ताभिः एव एनं पवयति द्वाभ्यां पवयति अहोरात्राभ्यामित्यहः रात्राभ्याम् एव एनं पवयति त्रिभिरिति त्रिभिः पवयति त्रयः इमे लोकाः येभिः एव एनं लोकैः पवयति पञ्चभिरिति पञ्चभिः पवयति पञ्चाक्षरेति पञ्चाक्षरा पङ्क्तिः पाङ्क्तः यज्ञः यज्ञाय एव एनं पवयति षड्भिरिति षड्भिः पवयति षड् वै ऋतवः ऋतुभिरित्यऋतुभिः एव एनं पवयति सप्तभिरिति सप्ताभिः पवयति सप्ता छन्दागंसि छन्दोभिरिति छन्दःभिः एव एनं पवयति नवभिरिति नवाभिः पवयति नव वै पुरुषे प्राणा इति प्राणाः सप्राणमिति सा प्राणम् एव एनं पवयति एकविगं सत्येत्येक विगं सत्या पवयति दशास्याः अङ्गुलयः दशापद्याः आत्मा एकविगंस इत्येकविगंसः यावान् एव पुरुषः तम् अपरिवर्गमित्यपरिवर्गम् पवयति चित्पतिरिति चित्पतिः त्वा पुनातु इति आह मनः वै चित्पतिरिति चित्पतिः मनसा एव एनं पवयति वाक्पतिरिति वाक्पतिः त्वा पुनातु इति आह वाचा एव एनं पवयति देवः त्वा सविता पुनातु इति आह सवितृप्रसूत इति सवितृप्रसूतः एव एनं पवयति तस्य ते पवित्रपद इति पवित्रपदे पवित्रेण यस्मै कां पुने तत् शकेयम् इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते यावन्तः वै देवाः यज्ञाय अपुनत ते एव अभवन् यः एवं विद्वान् यज्ञाय पुनीते भवति एव बहिः पवयित्वा अन्तः प्रेति पादयति मनुष्यलोक इति मनुष्यलोके एव एनं पवयित्वा भूतं देवलोकमिति देवलोकं प्रेति नयति अधीक्षितः एकया आहुत्येत्याहुत्या इति आहुः श्रुवेण चतस्रः जुहोति दीक्षितत्वायेति दीक्षितत्वाय शुचा पञ्चमीं पञ्चाक्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्क्तः यज्ञः यज्ञम् एव अवेति रुन्धे आकोत्या इत्याकोत्यै प्रयुज इति प्रायुजे अग्नये स्वाहा इति आह आकोत्येत्याकोत्या हि पुरुषः यज्ञम् अभीति प्रयुङ्क्त इति प्रायुङ्क्ते यजेजा इति मेधायि मनसे अग्नये स्वाहा इति आह मेधया हि मनसा पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति सरस्वत्यै पूष्णे अग्नये स्वाहा इति आह वाग् वै सरस्वती पृथिवी पूषा वाचा एव पृथिव्या यज्ञं प्रेतियुङ्क्ते आपः देवीः बृहतीः विश्वसम्भुव इति विश्वसम्भुवः इति आह याः वै वर्ष्याः ताः आपः देवीः बृहतीः विश्वसम्भुव इति विश्वसम्भुवः यत् एतत् यजुः न ब्रूयात् दिव्याः आपः अशान्ताः इमं लोकं येति गच्छेयुः आपः देवीः बृहतीः विश्वसम्भुव इति विश्वसम्भुवः इति आह अस्मै एव एनाः लोकाय समयति तस्मात् शान्ताः इमं लोकं येति गच्छन्ति द्यावा पृथिवी इति द्यावा पृथिवी इति आह द्यावा पृथिव्योरिति द्यावा पृथिव्योः। हि यज्ञः उरु अन्तरिक्षम् इति आह अन्तरिक्षे हि यज्ञः बृहस्पतिः नः हविषा वृधातु इति आह ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव अस्मै यज्ञम् अवेति रुन्धे यत् ब्रूयात् विधेः इति यज्ञस्थानमिति यज्ञस्थानं रुच्छेत् वृधातु इति आह यज्ञस्थानमिति यज्ञस्थानम् एव परीति वृणक्ति प्रजापतिरिति प्रजापतिः यज्ञम् असृजत सः अस्मात् सृष्टः पराङ् ऐते साः प्रेति यजोः अव्लीनात् प्रेति सामतं ऋक् उदिति अयच्छत् यत् ऋक् उदयच्छदिच्छत् अयच्छत् तत् औद्ग्रहणस्येत्यौद्ग्रहणस्य औद्ग्रहणत्वमित्यौद्ग्रहणत्वं ऋचा जुहोति यज्ञस्य उद्यत्या इत्युदयत्यै अनुष्टविद्यनोऽस्तु छन्दसाम् उदिति अयच्छत् इति आहुः तस्मात् अनुष्टुभेत्यनोऽस्तुभा जुहोति यज्ञस्य उद्यत्या इत्युदयत्यै द्वादश वात्सबन्धानीति वात्सबन्धानि उदिति अयच्छन् इति आहुः तस्मात् द्वादशभिरिति द्वादशभिः वात्सबन्धविद इति वात्सबन्ध विदः दीक्षयन्ति सा वै एषा ऋक् अनुष्टुकित्यनोऽस्तुक् वाक् अनुष्टुकित्यनोऽस्तुक् यत् एतया ऋचा दीक्षयति वाचा एव एनं सर्वया दीक्षयति विश्वे देवस्य नेतुः इति आह सावित्री एतेन मर्तः वृणीत सख्यम् इति आह पितृदेवत्येति पितृदेवत्या एतेन विश्वे रायः इषुध्यसि इति आह वैश्वदेवीति वैश्वदेवी एतेन द्युम्नं वृणीत पुष्यसे इति आह औष्णी एतेन सा वै एषा ऋक् सर्वदेवत्येति सर्वा देवत्या यत् एतया ऋचा दीक्षयति सर्वाभिः एव एनं देवताभिः दीक्षयति सप्ताक्षरमिति सप्त अक्षरं प्रथमं पदम् अष्टाक्षराणीत्यष्टा अक्षराणि त्रीणि यानि त्रीणि तानि अष्टौ उपेति यन्ति यानि चत्वारि तानि अष्टौ यद् अष्टाक्षरेत्यष्टा अक्षरात्तेन ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿದ್ದಾರೆ. ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಪುಷ್ಪಮಾಲೆ ಅದರ ಮೇಲೆ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸುತ್ತಿದ್ದಾರೆ. ಆಚರಿಸಿ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಕೂಡ ಅರ್ಪಿಸಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ನೆರವೇರಿಸಿಕೊಡ್ತಕ್ಕಂಥದ್ದು. ಈ ರೀತಿಯಾಗಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರೀನಿವಾಸ ದೇವರ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಲ್ಲಿ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡ ನಾವೆಲ್ಲರೂ ಕೂಡ ಅವರೀರ್ವರ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾದಂತಹ ಭಕ್ತರಾಗಿದ್ದೇವೆ ಅನ್ನುವುದರಲ್ಲಿ ಮತ್ತೊಂದು ಮಾತಿಲ್ಲ. ಬಹಳ ಸುಂದರವಾದ ರೀತಿಯಿಂದ ಅಲಂಕೃತರಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು, ಶ್ರೀನಿವಾಸ ದೇವರು ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ತುಳಸಿಯ ಮಾಲೆಯನ್ನು ಕೂಡ ಧರಿಸಿದ್ದಾರೆ. ತುಳಸಿ ಅಂದರೆ ಭಗವಂತನಿಗೆ ಬಹಳ ಇಷ್ಟ. ತುಳಸಿ ಇಲ್ಲದ ಪೂಜೆ ವಲ್ಲನೋ ಹರಿಗೊಳ್ಳನೋ ಎಂಬುದಾಗಿ ದಾಸರು ತಿಳಿಸ್ತಾರೆ. ಅಂತಹ ತುಳಸಿಯ ಮಾಲೆಯನ್ನೇ ಧರಿಸಿದಂಥವನಾಗಿ, ಅತ್ಯಂತ ಸುಂದರವಾದ ಅಲಂಕಾರವನ್ನು ಪಡೆದುಕೊಂಡಂಥವನಾಗಿ ಲೋಕಕ್ಕೆಲ್ಲ ದಿವ್ಯವಾದಂತಹ ತಮ್ಮ ಈರ್ವರ ದರ್ಶನದ ಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಡುತ್ತಾ ನಮ್ಮಿಂದ ಸಾಧನೆಯನ್ನು ಮಾಡಿಸುತ್ತಿದ್ದಾರೆ. ಇಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಬಹಳ ಮುಖ್ಯವಾಗಿರತಕ್ಕಂತಹ ಕನ್ಯಾದಾನ ಅನ್ನತಕ್ಕಂತಹ ಕೈಂಕರ್ಯ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯ ಸೌಹಾರ್ದತೆಯಿಂದ ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸುವಂಥವರಾಗ್ತಾ ಇದ್ದೇವೆ. ನಮ್ಮ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ಇಂತಹ ಸದುಪಯೋಗವನ್ನು ಪಡೆದುಕೊಂಡಿರ್ತಕ್ಕಂತಹ ನಾವೆಲ್ಲರೂ ಕೂಡ ಆ ಭಗವಂತನ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾದಂಥವರು. ನಾವು ಮಾತ್ರ ಅಲ್ಲದೆ ನಮ್ಮ ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನು ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಮಾಡುವ ಹೊಣೆ ನಮ್ಮೆಲ್ಲರ ಮೇಲಿರುವಂತಹದ್ದಾಗಿದೆ. ಆ ಕಾರ್ಯವನ್ನು ನಾವು ಮಾಡುತ್ತಾ ವಿಶೇಷವಾದ ರೀತಿಯಿಂದ ತಾಯಿಯ ತತ್ವಜ್ಞಾನವನ್ನು, ಭಗವಂತನ ತತ್ವಜ್ಞಾನವನ್ನು ಪಡೆದುಕೊಳ್ಳಲಿಕ್ಕಾಗಿ ಜ್ಞಾನ ಭಕ್ತಿ ವೈರಾಗ್ಯವನ್ನು ನೀಡಿ ನಮ್ಮನ್ನು ಉದ್ಧರಿಸಿ ಎಂಬುದಾಗಿ ಜಗತ್ತಿನ ಆದಿದಂಪತಿಗಳಾಗಿರ್ತಕ್ಕಂತಹ ಇವರೀರ್ವರಲ್ಲಿಯೂ ಕೂಡ ನಾವು ಭಕ್ತಿಯಿಂದ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸೋಣ. ಲೋಕ ಸಮಸ್ತ ಸುಖಿನೋ ಭವಂತು. ಕಾಲೇ ವರ್ಷತು ಪರ್ಜನ್ಯಃ ಪೃಥಿವೀ ಸಸ್ಯಶಾಲಿನಿ ದೇಶೋಯಂ ಕ್ಷೋಭರಹಿತಃ ಸಜ್ಜನಾಃ ಸಂತು ನಿರ್ಭಯಾಃ ಎಂಬುದಾಗಿ ಸ್ವಾರ್ಥವನ್ನು ಬದಿಗಿಟ್ಟು ಲೋಕದ ಒಳಿತನ್ನು ಪ್ರಾರ್ಥಿಸಿದ್ದು ಅಂತಾದರೆ ತಾಯಿ ಮತ್ತು ಭಗವಂತ ನಮ್ಮ ವಿಶೇಷವಾಗಿರ್ತಕ್ಕಂತಹ ಸಾಧನೆಯನ್ನು ನೆರವೇರಿಸುವಂತೆ ಮಾಡಿ ನಮ್ಮನ್ನು ಉದ್ಧರಿಸುತ್ತಾರೆ ಅನ್ನುವುದರಲ್ಲಿ ಮತ್ತೊಂದು ಮಾತಿಲ್ಲ. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ, ಪದ್ಮಾವತಿಯಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ನಾವು ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ಅರ್ಚಕ ವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಮಾಡುತ್ತಾ ವೇದವೇದ್ಯನಾದ ಶ್ರೀ ಶ್ರೀನಿವಾಸನನ್ನು ಸ್ತುತಿಸುತ್ತಾರೆ. ಅಂತಹ ಆ ವೇದಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ನಾವು ಕಾರ್ಯಕ್ರಮದ ವೈಭವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ, ಧನ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ ಪದ್ಮಾವತಿ ರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಇದು ವೇದ ಪಂಡಿತರ ಆ ವೇದಮಂತ್ರಗಳ ಧ್ವನಿಯನ್ನು ಕೇಳಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಸರ್ವಾಣಿ ಛಂದಾಗಂಸಿ ಯತ್ ಏತಯಾ ಆರ್ಚಾ ದೀಕ್ಷಯತಿ ಸರ್ವೇಭಿಃ ಏವಾಯೇನಂ ಛಂದೋಭಿರಿತಿ ಛಂದಃಭಿಃ ದೀಕ್ಷಯತಿ ಸಪ್ತಾಕ್ಷರಮಿತಿ ಸಪ್ತಾಕ್ಷರಂ ಪ್ರಥಮಂ ಪದಂ ಸಪ್ತಪದೇತಿ ಸಪ್ತಪದ ಶಕ್ವರಿ ಪಶವಃ ಶಕ್ವರಿ ಪಶೂನ್ ಏವ ಅವೇತಿ ರುಂಧೇ एकस्मात् अक्षरात् अनाप्तं प्रथमं पदं तस्मात् यत् वाचः अनाप्तं तत् मनुष्याः उपेति जीवन्ति पूर्णया जुहोति पूर्णः इव हि प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्त्यै न्यूनयेदिनि ऊनया जुहोति न्यूनादिनि ऊनाद् हि प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजत प्रजानामिति प्रजानां सृष्ट्यै सामे इतृक् सामे वै देवेभ्यः यज्ञाय अतिष्ठमाने इति कृष्णः रूपं कृत्वा अपक्रम्येत्यपक्रम्य अधिष्ठताम् ते अमन्यन्त यं वै इमे इति उपावर्ष्यत इत्युप आवर्ष्यतः सः इदं भविष्यति इति ते इति उपेति अमन्त्रयन्त ते इति अहोरात्रयोरित्याह रात्रयोः महिमानम् अपनिधायेत्यपनिधाय देवान् उपावर्तेतामित्युप आवर्तेतां एषः वै ऋचः वर्णः यत् शुक्लम् कृष्णाजिनस्येति कृष्ण अजिनस्य एषः साम्नः यत् कृष्णं ऋक्सामयोरित्यक् सामयोः शिल्पे इति सः इति आह ऋक्सामे इत्यक् सामे एव अवेति रुन्धे एषः वै अह्नः वर्णः यत् शुक्लं कृष्णाजिनस्येति कृष्ण अजिनस्य एषः रात्र्याः यत् कृष्णं यत् एव येनयोः तत्र न्यक्तमिति निअक्तं तत् एव अवेति रुन्धे कृष्णाजिनेनेति कृष्ण अजिनेन दीक्षयति ब्रह्मणः वै एतत् रूपं यत् कृष्णाजिनमिति कृष्ण अजिनं कार्ष्णि इति उपानहौ उपेति मुञ्चते ब्रह्मणा एव मृत्योः अन्तः धत्ते अन्तः मृत्योः धत्ते अन्तः वै अह्नः वर्णः यत् शुक्लं कृष्णाजिनस्येति कृष्ण अजिनस्य एषः रात्र्याः यत् कृष्णं। यत् एव येनयोः तत्र न्यक्तमिति निअक्तं तत् एव अवेति रुन्धे। कृष्णाजिनेनेति कृष्णा अजिनेन दीक्षयति ब्रह्मणः वै एतत् रूपं यत् कृष्णाजिनमिति कृष्णा अजिनं ब्रह्मणा एव एनं दीक्षयति। इमां धियं शिक्षमाणस्य देवा इति आह यथा यजुरिति यथा यजुः एव एतत् गर्भः वै एषः यत् दीक्षितः उल्पं वासः प्रेति ऊर्णुते तस्मात् गर्भाः प्रावृताः जायन्ते न पुरा सोमस्य क्रयाद् अपेति ऊर्ण्वीत यत् पुरा सोमस्य क्रयाद् अपोर्ण्वीतेत्यप ऊर्ण्वीत गर्भाः प्रजानामिति प्रजानां परापातुका इति परापातुकाः स्युः क्रीते सोमे अपेति ऊर्णुते जायते एव तत् अथो इति यथा वशीयागुंसं प्रत्यपोर्णुत इति प्रति अपोर्णुते तादृक् एव तत् अङ्गिरसः सुवर्गमिति सुवहागं लोकं यन्तः ऊर्जं वीति अभजन्त ततः यत् अत्यशिष्यतेत्यति अशिष्यत ते शराः अभवन् ऊर्क् वै शराः यत् शरमयीति शरामयी मेखला भवति ऊर्जं एव अवेति रुन्धे मध्यतः समिति नह्यति मध्यतः एव अस्मै ऊर्जं दधाति तस्मात् मध्यतः ऊर्जा भुञ्जते ऊर्ध्वं वै पुरुषस्य नाभ्यै मेध्यम् अवाचीनम् अमेध्यं यत् मध्यतः सन्नह्यतीति सन्नह्यति मेध्यं च एव अस्य अमेध्यं च व्यावर्तयतीति वि आवर्तयति इन्द्रः वृत्राय वज्रं प्रेति अहरत् सः त्रेधा वीति अभवत् स्व्यः तृतीयं रथः तृतीयं यूपः तृतीयं ये अन्तःशरा इत्यन्तः शराः अशीर्यन्त ते शराः अभवन् तत् शराणां शरत्वमिति शरत्वं वज्रः वै शराः क्षुत् खलु वै मनुष्यस्य भ्रातृव्यः यत् शरमयीति शरामयी मेखला भवति वज्रेण एव साक्षादिति सा अक्षात् क्षुधं भ्रातृव्यं मध्यतः अपेति हते त्रिवृतिति त्रिवृत् भवति त्रिवृतिति त्रिवृत् वै प्राण इति प्राणः त्रिवृतमिति त्रिवृतम् एव प्राणमिति प्राणं मध्यतः यजमाने दधाति पृथ्वी भवति रज्जूनां व्यावृत्या इति वि आवृत्यै मेखलया यजमानं दीक्षयति योक्त्रेण पत्नीं मिथुनत्वायेति मिथुनत्वाय यज्ञः दक्षिणाम् अभीति अध्यायत् तां समिति अभवत् तत् इन्द्रः अचायत् सः अमन्यत यः वै इतः जनिष्यते सः इदं भविष्यति इति तां प्रीति अविशत् तस्याः इन्द्रः एव अजायत सः अमन्यत यः वै मत् इतः अपरः जनिष्यते सः इदं भविष्यति इति तस्याः अनुमृश्येत्यनुमृश्य योनिं येति अच्छिनत् सा सूतवसेति सूतवसा अभवत् तत् सूतवसाया इति सूतवसायै जन्म तां हस्ते नीति अवेष्टयत तां मृगेषु नीति अदधात् सा कृष्णविषाणेति कृष्णविषाणा अभवत् इन्द्रस्य योनिः असि मा हिगुंसीः इति कृष्णविषाणामिति कृष्णविषाणां प्रेति यच्छति स योनिमिति स योनिं एव यज्ञं करोति स योनिमिति स योनिं दक्षिणा स योनिमिति स योनिम् इन्द्रं स योनित्वायेति स योनित्वाय कृष्ययित्वा। सुसस्याया इति सोसस्यायै इति आह तस्मात् अकृष्टपच्या इत्यकृष्टपच्याः ओषधयः पच्यन्ते सुपिप्पलाभ्य इति सुपिप्पलाभ्यः त्वा ओषधीभ्य इत्योषधीभ्यः इति आह तस्मात् ओषधयः फलं गृह्णन्ति यत् हस्तेन कण्डूयेत पामनं भावुका इति पामनं भावुकाः प्रजा इति प्रजाः स्युः यत् स्मयेत नग्नं भावुका इति नग्नं भावुकाः कृष्णविषाणयेति कृष्णविषाणया कण्डूयते अपि गृह्य स्मयते प्रजानामिति प्रजानां गोपीथाय न पुरा दक्षिणाभ्यः नेतोः कृष्णविषाणामिति कृष्णविषाणाम् अवेति यत् पुरा दक्षिणाभ्यः नेतोः कृष्णविषाणामिति कृष्णविषाणाम् अवचतेदित्यवचतेद् योनिः प्रजानामिति प्रजानां परापातुकेति परापातुका स्यात् नीतासु दक्षिणासु चात्वाले कृष्णविषाणामिति कृष्णविषाणां प्रेति अस्यति योनिः वै यज्ञस्य चात्वालं योनिः कृष्णविषाणेति कृष्णविषाणा योनौ एव योनिं दधाति यज्ञस्य स योनित्वायेति स योनित्वाय वाक् वै देवेभ्यः अपेति अक्रामत् यज्ञाय अधिष्ठमाना सा वनस्पतीन् प्रेति अविशत् सा एषा वाक् वनस्पतिषु वदति या दुन्दुभौ या वीणायां यत् दीक्षितदण्डमिति दीक्षितदण्डं प्रयच्छतीति प्रयच्छति वाचं एव अवेति रुन्धे औदुम्बरः भवति ऊर्ग् वै उदुम्बरः ऊर्जम् एव अवेति रुन्धे मुखेन संमित इति संमितः भवति मुखतः एव अस्मै ऊर्जं दधाति तस्मात् मुखतः ऊर्जा भुञ्जते। वाक् वै देवेभ्यः अवेति अक्रामत् यज्ञाय अधिष्ठमाना सा वनस्पतीन् प्रेति अविशत् सा एषा वाक् वनस्पतिषु वदति या दुन्दुभौ या तूनवे या वीणायां यत् दीक्षितदण्डमिति दीक्षितदण्डं प्रयच्छतीति प्रयच्छति वाचं एव अवेति रुन्धे औदुम्बरः भवति ऊर्ग् वै उदुम्बरः ऊर्जं एव अवेति रुन्धे मुखेन संमित इति संमितः भवति मुखतः एव अस्मै ऊर्जं दधाति तस्मात् मुखतः ऊर्जा भुञ्जते। क्रीते सोमे मैत्रावरुणायेति मैत्रावरुणाय दण्डं प्रेति यच्छति मैत्रावरुण इति मैत्रावरुणः हि पुरस्तात् ऋत्विग्भ्य इत्यर्त्विकेभ्यः वाचं विभजतीति विभजति तां ऋत्विजः यजमाने प्रतीति स्थापयन्ति स्वाहा यज्ञं मनसा इति आह मनसा हि पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् इति आह द्यावा पृथिव्योरिति द्यावा पृथिव्योः हि यज्ञः स्वाहा पुरोः अन्तरिक्षात् इति आह अन्तरिक्षे हि यज्ञः स्वाहा यज्ञं वातात् यतिरभे इति आह अयं वावायः पवते सः यज्ञः तम् एव साक्षादिति साक्षात् यतिरभते पुष्टि इति करोति वाचं यच्छति यज्ञस्य धृत्री अधीक्षिष्ट अयं ब्राह्मणः इति त्रिः उपागस्वित्युपागंसो आह देवेभ्यः एव यज्ञं प्रेति आह त्रिः उच्चैः उभयेभ्यः एव एनं देव मनुष्येभ्य इति देवा मनुष्येभ्यः प्रेति पुरा नक्षत्रेभ्यः वाचं वीति सृजेते यत् पुरा नक्षत्रेभ्यः वाचं विसृजेदिति विसृजेत् यज्ञम् वीति छिन्द्यात् उदितेष्विद्युत् नक्षत्रेषु व्रतं कुरुत इति वाचं वीति सृजति गद्यव्रतगति गद्याव्रतः वै दीक्षितः यज्ञम् एव अभीति वाचं वीति सृजति यदि विसृजेदिति विसृजेत् वैष्णवीं ऋचम् अन्विति ब्रूयात् यज्ञः वै विष्णुः यज्ञेन एव यज्ञं समिति तनोति देवीं धियं मनामहे इति आह यज्ञम् एव तत् मृदयति सुपारेति सुपाराः असत् वसे इति आह वृष्टिपृथिवी वृष्टिः एव अवेति रुन्धे तेजो वसीज आयत् सम्भूतं भूतां चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपग्रस्तपन्नभितपन् रोचनो रोचमानः शोभन शोभमानः कल्याणः। చూడదిదే కాతాళము మరపో కడకంట చూడదిదే కాతాళము మరపో పడితే ఎప్పుడు నీ. ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति होतव्यं दीक्षितस्य न होतव्या इति हविः वै दीक्षितः यत् जुहुयात् यजमानस्य अवदायेत्यवादाय जुहुयात् यत् न जुहुयात् यज्ञपरुरिति यज्ञपरुः अन्तः यात् ये देवाः मनो जाताः मनः जाताः मनोयुज इति मनः युजः इति आह प्राणा इति प्राणाः वै देवाः मनो जाताः इति मनः जाताः मनोयुज इति मनः युजः तेषु एव परोक्षमिति परः अक्षं जुहोति तत् न इवाहुतं न इव अहुतं सबन्धं वै दीक्षितं रक्षागुंसि जिघागुं सन्ति अग्निः खलु वै रक्षो हेति रक्षः अग्नेः त्वं शुचि वयं शुचिमन्धिषीमहि अग्निं एव अधिपामित्यधीपां कृत्वा स्वपति रक्षसाम् अपहत्या इत्यपहत्यै अव्रत्यम् इव वै एषः करोति यः दीक्षितः स्वपिति त्वम् अग्नेः व्रतपा इति व्रतपाः असि इति आह अग्निः वै देवानां व्रतपतिरिति व्रतपतिः सः एव एनं व्रतम् एति रम्भयति देवः एति मर्त्येषु एति इति आह देवः एषः सन् मर्त्येषु त्वं यज्ञेषु ईड्यः इति आह एतं हि यज्ञेषु ईडते अपेति वै दीक्षितात् सुषुपुरः इन्द्रियं देवताः क्रामन्ति विश्वे देवाः अभीति मां केति अववृत्रन् इति आह इन्द्रियेण एव एनं देवताभिः समिति नयति यत् एतत् यजुः न ब्रूयात् यावतः एव पशून् अभीति दीक्षेत तावन्तः अस्य पशवः स्युः दास्वा इयते दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणां दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन। सफल मनोरथ साधन शुभदे सरसिज मुखी सारसनयने। हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी सरसिजमुखी सारसनयने सफल मनोरथ साधन शुभदे सरसिजमुखी सारस नयने। भवभयभञ्जनी भक्तजनावनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भवनुत सद्गुणे पाहि नारायणी भुवि परदेवते सुविमलचरिते भवनुत सद्गुणे पाहि नारायणी सरसिजमुखी सारसनयने सफल मनोरथ साधन शुभदे सरसिजमुखी। सा।